ॐ श्री गणेशाय नमः। अथ श्री विष्णुस्तोत्रम्। श्री महादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः केशवः केशिहा कल्पः सर्वकारणकारणम् कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विष्णुसेनो हुतासनः ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः तपोवासो दमोवासः सत्यवासः सनातनः पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः शङ्खी चक्री गदी सारङ्गी लाङ्गली मुसली हली किरीटी कुण्डली हारी मेखली कवची ध्वजी जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः सारथिः सात्विकः स्वामी सामवेदप्रियः समः सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः नमो देवादिदेवाय विष्णवे शाश्वताय च अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः केशवः केशिहा कल्पः सर्वकारणकारणम् कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च। माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं सदा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोऽच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोऽच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः। श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुसली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः केशवः केशिहा कल्पः सर्वकारणकारणं कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विष्णुसेनो हुतासनः ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः तपोवासो दमो वासः सत्यवासः सनातनः पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली किरीटी कुण्डली हारी मेखली कवची ध्वजी जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः सारथिः सात्विकः स्वामी सामवेदप्रियः समः सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः त्वं स्वाहा त्वं सदा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वामनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वामनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली। किरीटी कुण्डली हारी मेखली कवची ध्वजी। जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः। शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः। सारथिः सात्विकः स्वामी सामवेदप्रियः समः। सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः। स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः। त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः। त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः। नमो देवादिदेवाय विष्णवे शाश्वताय च। अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच। इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः। उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः। श्रीमहादेव उवाच। विष्णोर्जिष्णोर्विभुर्देवो यज्ञेशो यज्ञपालकः। प्रभविष्णोऽग्रशिष्णुश्च लोकात्मा लोकपालकः। केशवः केशिहा कल्पः सर्वकारणकारणम्। कर्म कृत्वा मनाधीशो वासुदेवः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विष्णुसेनो हुतासनः। ज्योतिष्मान् दुतिमान् श्रीमान् आयुष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः। नरसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः। आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः। गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषीकेशो विभुर्दामोदरो हरिः। त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः। वामनो दुष्टदमनो गोविन्दो गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्ध्रुवः शुचिः। कारुण्यः करुणो व्यासः पापः शान्तिर्वर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दारगिरिकीर्तनः। बदरीनिलयः शान्तस्तपस्वी वैद्युत्प्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो दमो वासः सत्यवासः सनातनः। पुरुषः पुष्कलः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णः पूर्तिर्पुराणज्ञः पुण्यज्ञः पुण्यवर्धनः। शङ्खी चक्री गदी सारङ्गी लाङ्गली मुशली हली किरीटी कुण्डली हारी मेखली कवची ध्वजी जिष्णुर्जेता महावीरः शत्रुघ्नः शत्रुतापनः शान्तः शान्तिकरः शास्ता शङ्करः सन्तनुस्तुतः सारथिः सात्विकः स्वामी सामवेदप्रियः समः सावनः साहसी सत्त्वः सम्पूर्णांशः समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकीर्तनः स्तुतः सुरासुरैरीशा प्रेरकः पापनाशनः त्वं यज्ञस्य वषट्कारस्त्वमोङ्कारस्त्वमग्नयः त्वं स्वाहा त्वं स्वधा देव त्वं सुधा पुरुषोत्तमः नमो देवादिदेवाय विष्णवे शाश्वताय च अनन्ताय प्रमेयाय नमस्ते गरुडध्वज। मार्कण्डेय उवाच इत्येतर्नामभिर्दिव्यैर्संस्तुतो मधुसूदनः उवाच प्रकटीभूत्वा देवान् सर्वान्निदं वचः।